सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद दशकं 93 पाठपदल्लां गुरु श्लोकास 1-5 बंधु स्नेहं विजह्याम बंधु स्नेहं विजह्याम बंधु स्नेहं विजह्याम तवहि करुणया तवहि करुणया तवहि करुणया त्वय्युपावेशितात्मा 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 सर्वं त्यक्त्वा चरेयम् सर्वं त्यक्त्वा चरेयम् सर्वं त्यक्त्वा चरेयम् सकलमपि जगत् सकलमपि जगत् सकलमपि जगत् वीक्षमाया विलासम् वीक्षमाया विलासम् वीक्षमाया विलासम् नानात्वाद् भ्रान्तिजन्यात् नानात्वाद् भ्रान्तिजन्यात् नानात्वाद् भ्रान्तिजन्यात् सति खलु गुण सति खलु गुण सति खलु गुण दोषावबोधे विधिर्वा दोषावबोधे विधिर्वा दोषावबोधे विधिर्वा व्यासे दो वा कथं तौ व्यासे दो वा कथं तौ व्यासे दो वा कथं तौ त्वयि निहितमतेः त्वयि निहितमतेः त्वयि निहितमतेः वीतवैषम्य बुद्धे वीतवैषम्य बुद्धे वीतवैषम्य बुद्धे बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगत् वीक्षमाया विलासं नानात्मात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासे दो वा कथं तौ त्वयि निहितमतेः वीतवैषम्य बुद्धेः क्षुतृष्णालोपमात्रे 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 सततकृतधियो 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 जन्तवः सन्त्यनन्ताः जन्तवः सन्त्यनन्ताः जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् तेभ्यो विज्ञानवत्वात् तेभ्यो विज्ञानवत्वात् पुरुषैः वरः पुरुषैः वरः पुरुषैः वरः तज्जने दुर्लभैव तज्जने दुर्लभैव तज्जने दुर्लभैव तत्राप्यात्मात्मनः स्यात् तत्राप्यात्मात्मनः स्यात् तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः सुहृदपि च रिपुः सुहृदपि च रिपुः यस्त्वयि न्यस्तचेताः यस्त्वयि न्यस्तचेताः यस्त्वयि न्यस्तचेताः तापोचित्तेरुपायम् तापोचित्तेरुपायम् तापोचित्तेरुपायम्
स्मरति सहि सुकृत स्वात्मवैरी ततोऽन्यः चुत्तृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुषैः वरः तज्जनेर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयि न्यस्तचेताः तापो चित्तेरुपायं स्मरति स हि सुकृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव नहि गुरुः लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिः नहि चलति ततः सच्छमां शिक्षयेयम् विषयपरिचयेऽपि अप्रसक्तिं समीरात् व्याप्तत्वञ्चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च तत्कारुण्ये प्रवृत्ते कैव नहि गुरुः लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिः नहि चलति ततः सक्षमां शिक्षयेयम् कृग्नीयामीशतत्तत् विषयपरिचयेऽपि अप्रसक्तिं समीरात् व्याप्तत्वञ्चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च स्वच्छस्यां पावनोऽहम् मधुर उदकवत् वग्निवन्मास्मगृहणाम् सर्वाणीनोऽपि दोषम्
तरुषु तमिव माम् तरुषु तमिव माम् तरुषु तमिव माम् सर्वभूतेष्वेयाम् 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 पुष्टिर्नष्टिकलानां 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 शशिनैवतनोः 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 नात्मनोऽस्तीति विद्याम् नात्मनोऽस्तीति विद्याम् नात्मनोऽस्तीति विद्याम् तोया दिव्यस्त तोया दिव्यस्त तोया दिव्यस्त मार्तांडवदपि च तनुषु मार्तांडवदपि च तनुषु मार्तांडवदपि च तनुषु एकतां तत्प्रसादात् एकतां तत्प्रसादात् एकतां त्वत्प्रसादात् स्वच्छस्यां पावनोऽहं मधुर उदकवत् वग्निवन्वास्म गृह्णां सर्वानीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयाम् पुष्टिर्नष्टिर्कलानां शशिनैव तनोः नात्मनोऽस्तीति विद्यां तोया दिव्यस्त मार्तांडवदपि च तनुषु एकतां तत्प्रसादात्। स्नेहाद्व्यादास्तपुत्र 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 व्यसनमृतकभूतायितो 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 मास्मभूवम् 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 प्राप्तं प्राश्नं सहेय प्राप्तं प्राश्नं सहेय प्राप्तं प्राश्नं सहेय क्षुदमपि सयुवत् क्षुदमपि सयुवत् क्षुदमपि सयुवत् सिन्धुव श्यामगादः सिन्धुव श्यामगादः सिन्धुव श्यामगादः मापप्तं योषिदादौ मापप्तं योषिदादौ मापप्तं योषिदादौ शिकिनि शलभवत् शिकिनि शलभवत् शिकिनि शलभवत् भृङ्गवत् सारभागी भृङ्गवत् सारभागी भृङ्गवत् सारभागी भूयासं किन्तु तद्वत् भूयासं किन्तु तद्वत् भूयासं किन्तु तद्वत् धनचयनवशान् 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 माघमीश प्रणेशम् माघमीश प्रणेशम् माघमीश प्रणेशम् स्नेहाद्व्यादास्तपुत्र व्यसनमृतकपोतायितो मास्मभूवम् प्राप्तं प्राश्नं सहेय क्षुदमपि सयुवत् सिन्धुव श्यामगादः मापप्तं योषिदादौ शिकिनि शलभवत् भृङ्गवत् सारभागी भूयासं किन्तु तद्वद् धनचयनवशान् माघमीश प्रणेशम्।
सर्वत्र गोविंद नाम संकीर्तनम् गोविंद गोविंद। लाइक शेयर एंड सब्सक्राइब टू आन्मीक सारंग।